बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरु माहि गुंसीः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदजक्ष्मगुं सुमना असत् अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषक् अहीगश्च सर्वान् जम्भजन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशाखं हेळयेमहे असव्यो वसर्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि स दृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरार्त्नियोर्ज्याम् याश्च ते हस्त इषवः पराता भगवो वपा अपतत्य धनुस्त्वगुं सहस्राक्षशतेषु ते निशीर्य शल्यानाम् मुखा शिवो नः सुमना भव विज्यन् धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येष व आभुरस्य निषङ्गथिः याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमजक्ष्मजा परिभुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुत ते नवो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो जयिषधिस्तवार् अस्मिन्निधेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय देवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिरे पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथा विने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनान् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमो नम उच्चैर्घोषाय पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानाम् पतये नमो नमो निषङ्गिण इषधिमते तस्कराणाम् पतये नमो नमो वञ्चते स्तायूनाम् पतये नमो नमो निचेरवे परिचरायारण्यानाम् पतये नमो नमः सृकाविभ्यो जिघागुंसद्भ्यो मुष्णताम् पतये नमो नमोऽसि मद्भ्यो नक्तञ्चर प्रकुन्तानाम् पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानाम् पतये नमो नम इषुमद्भ्यो धन्वाविभ्यो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो वो नमो नमोऽस्यद्भ्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगम्
नमो नमो घृत्सेभ्यो घृत्सपदिभ्यश्च वो नमो व्रातेभ्यो व्रातपदिभ्यश्च वो नमो गणेभ्यो गणपतिभ्यश्च वो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो रथेभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलाले कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः धन्वकृद्भ्यश्च वो नमो मृगजिभ्यश्वनिभ्यश्च वो नमो नमश्वभ्यश्वपदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिबिविष्टाय च नमो पीठष्टमाय च श्रुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्रियाय च प्रथमाय च नम आशवे जाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च गरिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय ध्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्द्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नमः शूराय च वविन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णाय प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च नीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रियाय च तप्याय च नमो रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च ॐ नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय पशुपतये उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो चहनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाज्याय च नमः शष्प्याय च नमः सिगत्याय च प्रबाह्याय च नमः इरण्याय च प्रपथ्याय च नमः किगुमिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो घृताय च नमः कल्प्याय च केत्याय च नमः काट्याय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च यस्याय च नमः हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पन्याय पन्नशद्याय च नमः पगुरमाणाय च विघ्नते च नमः आख्यदते च प्रख्यदते च नमः देवानागुम्भृतकेभ्यो नमो क्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आविर्हतेभ्यो नमः आमीर्वत्केभ्यः द्रापे अन्धस्पदे दरिद्रन्नीललोहिता येषाम् पुरुषाणाम् येषाम् पशूनाम् माभेर्माभोमो येषाम् किञ्चनामत् या ते रुद्रशिवाधरो शिवा विश्वाहभेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागम् रुद्राय तपसे कपर्दिने जगद्वीराय प्रपरामहे पतिम् यथा नश्यपतग्निर्दहनं
प्रतिपदे चतुष्पदे विश्वं पुष्टं ग्रामे मृडानो रुद्रो मयस्प्रतिक्षयद्वीराजनमसा विधेमते शमनराजतादृश्यापतरुद्रप्रणीतौ मानो महान्तमुतमानो अभगं मानमुक्षन्तमुतमानमुक्षितम् मानो पितरं मोदपातरं प्रियामास्तनुभो रुद्ररीर्षः मानस्तोकेतन हेमान आयुषिमानो गोषुमानो श्वेषु रीर्षः वीरान्मानो रुद्रभावितोऽवधीरः विष्मन् नमसा विधेमते आरात्ते गोघ्र उत पूरुषघ्ने क्षयद्वीराय सुम्नभस्मेते अस्तु रक्षाजनो अधिजदेव ब्रूह्यथा जनः शर्म यच्छद्विपरः स्तुहि श्रुतम् गर्तसदञ्युवानम् मृगन्न भीममुपहत्नुमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमीढ्वस्तोकायतनजाय मृडजा मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिम् वसान आचर पिनाकम् बिभ्रदागहि विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम् हेतयोऽन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तम हेतयः तासामीशानो भगवः पराचीना मुखाकृधि सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुम् सहस्रयोजने वदन्वानि तन्मसि अस्मिन्महत्यर्णवेऽन्तरिक्षे भवादि नीलग्रीवाश्रितिकण्ठाः शर्वा अधाक्षमाजराः नीलग्रीवाश्रितिकण्ठादिवगुम् रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम् पथि रक्षय ऐलमृदायव्युधः ये तीर्थानि प्रचरन्ति सृगावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्थिरे तेषागुम् सहस्रयोजने वदन्वानि तन्वसि नमो रुद्रेभ्यो ये पृथिव्याम् येऽन्तरिक्षे ये दिवि येषामन्नम् वात ऋषभिषपस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते न मृणयन्तु ते विष्मोयश्च नोद्वेष्टितम् वोजम्भे ददामि त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकपिब बन्धनान् मृत्योर्मुक्षीयवामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टुहि यस्विषुः सुधन्वायो विश्वस्य क्षयतिभेषयस्य यक्ष्वामहेसौ मनसाया रुद्रन्नमोऽभिर्देवमसूरन्दुवस्य अयम् मे हस्तो भगवानयम् मे भगावत्तरः अयम् मे विश्वभेषजोऽयम् शिवाभीमर्षणः एते सहस्रमयितम् पाशा मृत्यो मर्त्याय हन्तमे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानाम् ग्रन्थिरसुरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवो ते मा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसिद्धिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे प्राणश्च मे व्यानश्च मे सुश्च मे चित्तम् च आधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च म ओजश्च मे सहश्च म आयुश्च मे आत्मा च मे
तनूश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्यैष्ठ्यम् च म आधिपत्यम् च मे मन्युश्च मे भामश्च मे मश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राघुजा च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे त्विषश्च मे क्रीडा च मे मोदश्च मे जातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे सुकृतम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे सुखम् च मे सुपथम् च वरुद्धम् च वरुद्धिश्च मे क्लृप्तम् च मे क्लृप्तिश्च मे सुमतिश्च मे च मे मयश्च मे प्रियम् च मे नु कामश्च मे कामश्च मे सौमनसश्च मे भद्रम् च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे धर्ता च मे क्षेमश्च मे हृदिश्च मे विश्वम् च मे महश्च मे संविच्च मे ज्ञात्रम् च मे सूश्च मे प्रसूश्च मे वीरम् च मे लयश्च मृतम् च मे यक्ष्मम् च मे रामयश्च मे जीवातिश्च मे दीर्घायत्वम् च मे न मित्रम् च मे भयम् च मे सुखम् च मे शयनम् च मे सूषा च मे सुधिरम् च मे ऊर्च मे सूनृता च मे पयश्च मे रसश्च मे घृतम् च मे मधु च मे सद्धिश्च मे पीतिश्च मे कृषिश्च मे वृष्टिश्च मे चैत्रम् च म औद्भिद्यम् च मे रागश्च मे पुष्टम् च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूजश्च मे पूर्णम् च मे पूर्णतरम् च मे क्षितिश्च मे कूजवाश्च मे अन्नम् च मे क्षुच्च मे बृहजश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यम् च मेयश्च मे सीसम् च मे त्रपुश्च मे श्यामम् च मे लोहम् च मे अग्निश्च मे आपश्च मे विरुधश्च मे औषधयश्च मे कृष्णपच्यम् च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ताम् वित्तम् च मे वित्तिश्च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मेऽर्थश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मेऽश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षम् च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च म उपागुंशुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रगणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे तिग्राह्याश्च म ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे आर्योजनश्च मे इध्मश्च मे बर्हिश्च मे वेदिश्च मे धिष्टिगाश्च मे सृजश्च मे ग्रावाणश्च मे स्परवश्च म उपरवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृच्च म आधवनीयश्च म आग्नेयेभ्यम् च मे हविर्धानम् च मे ग्रहाश्च मे सुतश्च मे पुरोडाशाश्च मे पचकाश्च मे बभृथश्च मे स्वगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मे रङ्गरज्योतिषश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मरुदुश्च मे व्रतम् च मे होरात्रयोर्वृष्ट्या यज्ञेन कल्पेताम्
गर्भाश्च मे वत्साश्च मे त्रिगविश्च मे त्रिगवी च मे नित्यवाच्च मे नित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्ठवाच्च मे पष्ठौही च उक्षा च मे वशा च मर्षभश्च मे वेहश्च मे रड्वाञ्च मे आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग् यज्ञेन कल्पतामात्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादशक मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्चापिजश्च क्रतुश्च सुवश्च मूर्धाजव्यष्टियश्चान्त्याजनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुक्था मदानिषगुंसिषद्विश्वे देवाः सोक्तवाचः पृथिवीमातर्माहि गुंसीर् मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुपति वाजमुद्यासगुं शुश्रूषेण्याम् मनुष्येभ्यस्तम् मा देवा भवन्तु पितरोऽनुमदन्तु शान्तिः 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 ॐ ब्रह्मजज्ञानपितरुक्ममुपदधाति ब्रह्ममुखा वै प्रजापतिः प्रजा असृजत ब्रह्ममुखा एव तत्प्रजा यजमानः सृजते ब्रह्मजज्ञानमित्याह तस्मात् ब्राह्मणो मुख्यो भवति य एवं वेद ब्रह्मवादिनो वदन्ति न पृथिव्यान्नान्तरिक्षेण दिव्यग्निष्टेतव्य इति यत्पृथिव्याम् चिन्वेत पृथिवीगुं शुचार्पजेन्नौषधयो न वनस्पतयः ब्रह्मजज्ञानम् जज्ञानम् ब्रह्म ब्रह्मजज्ञानमिति जज्ञानम् ब्रह्म ब्रह्मजज्ञानमिति जज्ञानमितीति जज्ञानम् जज्ञानमिति रुक्मगुम् रुक्ममिति जज्ञानम् जज्ञानमिति रुक्मम् इति रुक्मगुम् रुक्ममितीति रुक्ममुपोपरुक्ममितीति रुक्ममुप रुक्ममुपोपरुक्मगुम् रुक्ममुपदधाति दधात्युपरुक्मगुम् रुक्ममुपदधाति उपदधाति दधात्युपोपदधाति ब्रह्ममुखा ब्रह्ममुखा दधात्युपोपदधाति ब्रह्ममुखा दधाति ब्रह्ममुखा ब्रह्ममुखा दधाति दधाति ब्रह्ममुखा वै वै ब्रह्ममुखा दधाति दधाति ब्रह्ममुखा वै ब्रह्ममुखा वै वै ब्रह्ममुखा ब्रह्ममुखा वै प्रजापतिः प्रजापतिर्वै ब्रह्ममुखा ब्रह्ममुखा वै प्रजापतिः ब्रह्ममुखा इति ब्रह्ममुखाः वै प्रजापतिः प्रजापतिर्वै वै प्रजापतिः प्रजाः प्रजाः प्रजापतिर्वै वै प्रजापतिः प्रजाः प्रजापतिः प्रजाः प्रजाः प्रजापतिः प्रजापतिः प्रजा असृजता सृजत प्रजाः प्रजापतिः प्रजापतिः प्रजा असृजता प्रजापतिरिति प्रजापतिः प्रजा असृगता सृगत प्रजाः प्रजा असृगत ब्रह्ममुखा ब्रह्ममुखा असृगत प्रजाः प्रजा असृगत ब्रह्ममुखाः प्रजा इति प्रजाः असृगत ब्रह्ममुखा ब्रह्ममुखा असृगता असृगत ब्रह्ममुखा एवैव ब्रह्ममुखा असृगता असृगत ब्रह्ममुखा एव ब्रह्ममुखा एवैव ब्रह्ममुखा ब्रह्ममुखा एव तत्तदेव ब्रह्ममुखा ब्रह्ममुखा एव तत् ब्रह्ममुखा इति ब्रह्ममुखाः एव तत्तदेवैव तत्प्रजाः प्रजास्तदेवैव तत्प्रजाः तत्प्रजाः प्रजास्तत्तत्प्रजा यजमानो यजमानः प्रजास्तत्तत्प्रजा यजमानः प्रजा यजमानो यजमानः प्रजाः प्रजा यजमानः सृगते सृगते यजमानः प्रजाः प्रजा यजमानः सृजते प्रजा इति प्रजाः यजमानः सृगते सृगते यजमानो यजमानः सृगते ब्रह्म ब्रह्म सृगते यजमानो यजमानः सृजते ब्रह्म सृगते ब्रह्म ब्रह्म सृगते सृगते ब्रह्मजज्ञानम् जज्ञानम् ब्रह्म सृगते सृगते ब्रह्मजज्ञानम् ब्रह्मजज्ञानम् जज्ञानम् ब्रह्म ब्रह्मजज्ञानमितीति जज्ञानम् ब्रह्म ब्रह्मजज्ञानमिति जज्ञानमितीति जज्ञानम् जज्ञानमित्याह हेति जज्ञानम् जज्ञानमित्याह
इत्याहेतीत्याह तस्मादाहेतीत्याह तस्मात् आह तस्मादाह तस्मात् ब्राह्मणो ब्राह्मणस्तस्मादाह तस्मात् ब्राह्मणः ब्राह्मणो ब्राह्मणस्तस्मात् ब्राह्मणो मुख्यो ब्राह्मणस्तस्मात् ब्राह्मणो मुख्यः ब्राह्मणो मुख्यो ब्राह्मणो मुख्यः मुख्यो भवति मुख्यो भवति मुख्यो भवति यो भवति मुख्यो भवति यः भवति यो भवति एवमेवं यो भवति एवं य एवमेवं यो य एवं वेद वेदैवं यो य एवं वेद वेदैवमेवं वेद ब्रह्मवादिनो वेदैवमेवं वेद ब्रह्मवादिनः वेद ब्रह्मवादिनो वेद ब्रह्मवादिनो वदन्ति ब्रह्मवादिनो वेद ब्रह्मवादिनो वदन्ति ब्रह्मवादिनो वदन्ति ब्रह्मवादिनो वदन्ति न वदन्ति ब्रह्मवादिनो वदन्ति न ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति न वदन्ति न पृथिव्यां न वदन्ति न पृथिव्यां न पृथिव्यां न पृथिव्यान्नान्तरिक्षे नान्तरिक्षेण दिविनान्तरिक्षेण दिवि न दिव्यग्निरग्निर्दिवि न दिव्यग्निः दिव्यग्निरग्निर्दिवि दिव्यग्निश्चेतव्योऽग्निर्दिवि दिव्यग्निश्चेतव्यः अग्निश्चेतव्यश्चेतव्यो अग्निरग्निश्चेतव्य इति चेतव्योऽग्निरग्निश्चेतव्य इति चेतव्य इति चेतव्यश्चेतव्य इति यद्यश्चेतव्य इति गद्यदिति गत् पृथिव्यां यदिति गत् पृथिव्यां यद्यत्पृथिव्यां चिन्वेत पृथिव्यां यद्यत्पृथिव्यां चिन्वेत पृथिव्यां चिन्वेत पृथिव्यां चिन्वेत पृथिवीं चिन्वेत पृथिव्यां चिन्वेत पृथिवीं चिन्वेत पृथिवीं चिन्वेत पृथिवीगुं शिका पृथिवीं चिन्वेत पृथिवीगुं शुचा पृथिवीगुं शुचा पृथिवीगुं शुचार्पयेत् शुचा पृथिवीगुं शुचार्पयेत् शुचार्पयेत् शुचार्पयेन्नार्पयेत् शुचार्पयेन्न अर्पयेन्नौषधयः नौषधय ओषधयो न नौषधयो न वनस्पतयो न औषधय ओषधयो न वनस्पतयः न वनस्पतयो न वनस्पतयः प्रवनस्पतयो न वनस्पतयः प्रवनस्पतयो वनस्पतयः प्रजायेरन् प्रवनस्पतयो वनस्पतयः प्रजायेरन् ॐ सोमो वा एतस्य राज्यमादत्ते यो राजासन् राज्यो वा सोमेन यजते देवसुवामेतानि हवीगुंषि भवन्ति एतावन्तो वै देवानागुं सभाः त एवास्मै सभान् प्रयच्छन्ति त एनं पुनः सुवन्ते राज्याय देवसु राजा भवति यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः इदक्षरपदभ्रष्टं मात्राहीनं यद्भवेत् జయగురుదత్త భక్తులకు మనవి, మీకందరికీ తెలుసు మైసూరులో అప్పాజీ వారు
జై గురుదత్త. శ్రీ గురుదత్త. హరి ఓం తత్సత్. ఇప్పుడు స్వామీజీ స్వర్ణ గౌరీ వ్రతం దగ్గర వెళుతున్నారు. మీరెవరు వాళ్ళ మీద పడద్దండి, అక్కడికి రావద్దండి. మీరు అక్కడ ఆరతి ఇచ్చేసి స్వామి బాగాను పశువు కుంకాలు తీసుకొని ఇక్కడ వచ్చి కూర్చుంటాను. వాళ్ళు కూడా ఇక్కడే వచ్చి సమర్పణ చేయాలి. వాళ్ళదంతా అయిన తర్వాత మిగతా వాళ్ళది ఏదేది కార్యక్రమాలు అంటే ఈ పూజా సమర్పణలు ఎవరైనా వాళ్ళు ఏర్పాటు చేసుకోవచ్చు. మీరు మాత్రం ఎవరు లేవటానికి వీల్లేదు. నేరుగా వచ్చి అక్కడ రావటం, పక్క నుంచి రావటం, ఇక్కడి నుంచి రావటం, అటుపక్క నుంచి ఇటుపక్క నుంచి వస్తే మొత్తం కార్యక్రమం చెడిపోతుంది. లేచి వచ్చేస్తాను. ఇక్కడ కూడా ఇటు నుంచి రావటం, అటు నుంచి రావటం, ఇట్లా వచ్చారు పై నుంచి రావటం. ఎవరైనా మంచి తెలిసిన వాళ్ళు విఐపీస్ ఎవరైనా వచ్చినా కూడా అరసను చెప్పను, లేచి వెళ్ళిపోతాను లోపలికి. ఏమీ మాట్లాడను. మాట్లాడితే కదా మీకు కోపం. మాట్లాడను. మాట్లాడద్దండి. నోరు ఊరికి అట్లా మూసుకొని ఉండండి అంతే. స్మరణ చేస్తూ ఉండండి, అమ్మవారిని స్మరణ చేస్తూ ఉండండి. వాళ్ళ వ్రతం చేసుకున్నారు, అమ్మవారిని పెట్టారు కలశం. స్వామి ఆరతి చేసేసి వాళ్ళు ఇచ్చేటువంటి పసుపు కుంకాలు తీసుకొని వచ్చేస్తాను ఇక్కడికి. వాళ్ళందరూ వ్రతం చేసుకున్నారు, అంత వ్రత దీక్ష ఇచ్చేస్తారు వాళ్ళు. వాళ్ళు వెళ్ళిపోయిన తర్వాత మిగతా సేవాకర్తలు, హోస్ట్ సేవాకర్తలు వాళ్ళంతా రావచ్చు. మధ్యలో లేచారు, నేను వెళ్ళిపోవాలని లేయటం కానీ, చాలా విఐపీ అని లేయటం కానీ, ఇక్కడి నుంచి ఏదో 10,000 సమర్పణ చేస్తున్నారని చెప్పటం కానీ, 1,00,000 రూపాయలు అక్కడి నుంచి ఇస్తున్నారని ఎవరైనా ప్రత్యేకంగా తీసుకురావటం కానీ, పైన ఉండేవాళ్ళు కింద ఉండేవాళ్ళ మెంబర్స్ వస్తే ఏమీ నేను మాట్లాడాను. వచ్చావా అని మాట్లాడాను, తీసుకొచ్చావా అని మాట్లాడాను. నేరుగా లోపల వెళ్ళిపోతాను. అదే అయ్యేది. ఇప్పుడు ఈరోజు అదే అయ్యేది. ఈరోజు రేపు ఎల్లుండి ఇదే అయ్యేది. మీకు ఫలం ఇది, వ్రతం ఇది. ఎందుకంటే అప్పాజీ రావాలని ఎవరు కూడా వేడుకొని టెంకాయ కట్టలేదు. అక్కడ ఫలం కట్టలేదు. ఫలం కడితే కదా స్వామి చూస్తుంటారు అప్పుడప్పుడు. రాలేదు అనే బదులు అందరూ మనసులో మనస్తృప్తిగా తీసుకొని ఇక్కడ ఫలాన్ని సమర్పణ చేస్తే వచ్చేవారు. ఆ బలం ఇంత అయినా కూడా మిగతా ఆశ్రమాలకు ఎందుకు వెళ్తా అంటే అంత బలం, ఆకర్షణ. ఏమీ పిలిచరు. మీరు ఊరికి పిలిచడం, ఫోన్లో పిలిచడం, రావటం, 2-3 రావటం, రాండి అనటం, విజయవాడ మర్చిపోయినారు అనటం, నోటుకు వచ్చినట్టు మాట్లాడటం. ఇవన్నీ విని ఊరికే ఉన్నాను అంతే. అవునా, కరెక్ట్, సరే అవును కరెక్ట్, రాలేదు చాలా రోజులైంది. వాళ్ళతో నేను కూడా చేరుకుంటాను కానీ కారణం చెప్పలే. ఇప్పుడు చెప్పాను కారణం. ఫలితం కావాలంటే హనుమంతుడికి, ఆంజనేయ స్వామికి ఫలాన్ని సమర్పణ చేస్తే కదా ఫలితం వస్తుంది మీకు. ఒట్టి సొంతమైన స్వామిని చూడాలనేటువంటి ఆశ కూడా లేదే మీకు. ఇంక మీదటైనా నేర్చుకోండి మీరు. ఆ ఫలితం రావటానికి ప్రతి ఒక్కరూ టెంకాయ కట్టండి. ఇంకెవరు అనౌన్స్మెంట్లు ఏం చేయొద్దండి. ఇదే అనౌన్స్మెంటు. జై గురుదత్త.